नदृशन्नुदार्यः सदृशो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथोजि अस्य सत्त्वानो हन्तेभ्यो करं नमः। प्रमुञ्च धन्वस्तमुभयो राज्ञोर्जम् यास्यति हसैकवः परात भगवो वप विजयन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नसया इकव आभूर्ष्य निखङ्गदि या ते तिर्मे दुष्टमहते बभूवते धनुः तयास्मान् विश्वतैक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् रणस्य विश्वतः अथो दैकुदिस्तवारे अस्मन् निधेहि तं मे उभाभ्यामुतते नमो बाहुभ्यां।